राजोवाच यया गुप्तः सहस्राक्ष सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्ममाख्याहि वर्मनारायणात्मकम् यदा तदा इनः शत्रून् येन गुप्तो जयन्मृदे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यम् वर्माः तदिहैकमनाशृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्रौदङ्मुख कृतस्वाङ्गकरन्यासो मन्द्राभ्याम् वाग्यतः शुचि। नारायणमयम् वर्म संनह्येद्भयागदे पादयोर्जानुनोरूर्वोः उदरे हृद्यतोरसि। मुखे शिरस्यानुपूर्व्याद् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमतापि वा करन्यासम् ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यम् गुष्टपर्वसु। न्यसेदृदय ओङ्कारम् विकारमनुमूर्धनि षकारम् तु भ्रुवोर्मध्ये नगारम् शिगया दिशेत्। वेगारम् नेत्रयोर्युञ्ज्यात् नगारम् सर्वसन्धिषु मगारमस्त्रमुद्दिश्य मन्त्रमूर्तेर्भवेद्बुधः। स विसर्गम् फडन्तम् तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानम् परमम् ध्यायेत् ध्येयम् षट्शक्तिभिर्युतम् विद्यातेजस्तवो मूर्तिम् इमम् मन्त्रमुदाहरेत्। ॐ हरिर्विदद्यान्मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मपदगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशान् ददानो अष्टगुणो अष्टबाहुः। जलेषु माम् रक्षतु मत्स्यमूर्ति यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावडुवामनो व्यात् त्रिविक्रमख्येवतु विश्वरूप। दुर्गेष्वडव्याजिमुगादिषु प्रभुः पायान्नृसिंहो असुरयूथपारिः। विमुञ्जतो यस्य महाटहासम् दिशो विनेदुर्न्यपदंश्च गर्भाः। रक्षत्वसौमाध्वनियज्ञकल्प स्वदंष्ट्रयोनीददरो वराः। रामो त्रिगूढेष्वदविप्रवासे स लक्ष्मणो व्याद्भरदाग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादात् नारायणः पादु नरश्च हासात्। दत्तस्त्वयोगाददयोगनाद पायाद्गुणेश कपिल कर्मबन्धात्। सनत्कुमारो वधुकामदेवात् हयः शीर्षा माम् पतिदेव हेळनात्। देवर्षिवर्य पुरुषार्चनान्तरात् कूर्मो हरिर्माम् निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपत्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा। यज्ञश्च लोकादवदा जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु भागण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रभातु धर्मावनायोरुकृतावतारः। माम् केशवो गदया प्रादरव्यात् गोविन्दासङ्गवमात्तवेणु। नारायण प्राण उदात्तशक्ति मध्यन्दिने विष्णुररीन्द्रपाणिः। देवोपराणे मधुहोग्रधन्वा सायम् त्रिधामा वधु माधवो माम्। दोषे हृषीकेश उदार्धरात्रे निशीद एगो वधु पद्मनाभ। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशो वसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यम् प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रम् युगान्दानलतिक्मनेमि भ्रमः समन्दात् भगवत्प्रयुक्तम्। दन्दग्धि दन्दग्धरि सैन्यमाशु कक्षम् यदा वादसगो हुदाशः। गदेश निस्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि। कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाम् चूर्णय चूर्णयारीन्। त्वम् यादुधानप्रमदप्रेतमातृ पिशाच विप्रग्रहघोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितः भीमस्वनोरेर्हृदयानि कम्पयन्। त्वम् तिग्मदारासि वरारि सैन्यम् ईश प्रयुक्तो मम छिन्दि छिन्दि। चक्षूंषि चर्मच्छतचन्द्रचादय द्विषामघोनाम् हरपापचक्षुषाम्। यन्नो भयम् गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च
सरीसृपेभ्योदंष्ट्रिभ्य भूतेभ्योऽहोभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयम् सद्य येन श्रेयप्रदीपकाः गरुडो भगवान् स्तोत्रस्तोपश्चन्दोमय प्रभु रक्षत्वशेषकृच्छ्रेभ्य विश्वक्सेनस्वनामभि सर्वापद्भ्यो हरेर्नाम रूपयानायुधानि न बुद्धीन्द्रियमनप्राणान् पान्तु पार्षदभूषणाः यदा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यदैकात्म्यानुभावानाम् विकल्परहितः स्वयं भूषणायुधलिङ्गाख्य दत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरि पातु सर्वैः स्वरूपैर्न सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्दाद् अन्तर्बहिर्भगवान् नारसिंहः प्रहाभयम् लोकभयम् स्वनेन सुतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातम् वर्मनारायणात्मकम् विचेष्यस्यञ्जसा येन दंशितो असुरयूतपान् एतद्धारयमाणस्तु यम् यम् पश्यति चक्षुषा पदा वा संस्पृशे सद्य साध्वसात् स विमुच्यते न कुतश्चिद्भयम् तस्य विद्याम् धारयतो भवेत् राजदस्युग्रहादिभ्य व्याघ्रादिभ्यश्च कर्हिचित् इमाम् विद्याम् पुरा कश्चित् कौशिको धारयन् द्विज योगधारणया स्वाङ्गम् जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरे गदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विचक्षयः गगनान्यपतत्सद्य स विमानो ह्यवाक्षिराः सवालकिल्यवचनात् अस्तीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्याम् स्नात्वा दामस्वमन्वगात् श्रीशुक उवाच यैदम् शृणुयात्काले यो धारयति चादृतः तम् नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एताम् विद्यामधिगतः विश्वरूपाच्च तक्रतुः त्रैलोक्यलक्ष्मीम् बुभुजे विनिर्जित्य मृदे असुरान् इति श्रीमद्भागवतमहापुराणे षष्ठस्कन्धे नारायणवर्मकथनम् नाम 8मोऽध्यायः।